सप्तशती देवी महात्म्यम् अथ अष्टमोऽध्यायः रक्तबीजवधः ध्यानम् ॐ अरुणां करुणातरङ्गिताक्षी धृतपाशाङ्कुशपुष्पबाणचापाम् अनिमादिभिरावृतां मयूकैः अहमित्येव विभावये भवानी। खण्डे च निघटे दैत्ये मुण्डे च विनिपातिते बहुलेषु सैन्येषु चैते ससुरेश्वरः ततः कोपपराधीन श्वेता शुम्भ प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामाधिदेशः अद्य सर्वबलैर्दैत्याः षडशीतिरुदायुधाः कम्बूनां सतुरशीतिर्निर्यान्तु सबलैर्वृताः कोटिवीर्याणि 50 असुराणां कुलानि वै कथं कुलानि दौम्राणां निर्गच्छन्तु ममाज्ञया पालका दौर्हृदा मौर्याः कालकेया सतासुराः सिद्धाय सज्जा निर्यान्तु आज्ञया सरिता मम विद्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः दुर्जगाम महासैन्यै सहस्रै भगवीर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् व्यासने पूरयामास धरणे गगनान्तरम् तत सिंहो महानादम् अतीव कृतवान् नृप घण्टास्वनेन तन्नादम् अम्बिका सोपबृंहयत् धनुर्जा सिंहघण्टानां नादापूरितदिग्मुखां विनादे भीषणे काली दिव्ये विस्तारिताननां तं निनादम् उपाश्रित्य दैत्यसैन्ये चतुर्दिशं देवी सिंहसता काली सरोषै परिवारिताः एतस्मिन् अन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहानाम् अतिवीर्यबलान्विताः ब्रह्मेशगुगविष्णूनां सतेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैः चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव तत्शक्तिः असुरान् योद्धुमाययौ हंसविमानाग्रे साक्षात् सूत्रकमण्डलुः आयाता ब्रह्मणशक्तिः ब्रह्माणि सा विधीयते माहेश्वरी विशारूढा त्रिशूलवरधारिणी महायुगलया प्राप्ता चन्द्ररेखाविभूषणा कौमारी शक्तिहस्ताक्षात् मयूरवरवाहना योद्धुमभ्यायो दैत्यान् अम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिः गरुडोपरिसंस्थिता शङ्खचक्रगदाशार्ङ्ग खड्ग अस्ताभ्युपाययो यज्ञवारावमतुलं रूपं या बिभ्रतो हरेः शक्तिसाप्यायौ तत्र वारागिं बिभ्रती तनुं नारसिंहे निसिंहस्य बिभ्रति सदृशं वपुः साक्षात् तत्र हताक्षेप सुप्तनक्षत्रसंहतिः वज्रहस्ता तथैवेन्द्री गजराजोपरि स्थिता प्राप्ता सकस्रनयना यथा चक्रशतैव सा ततः परिवृतस्ताभिः ईशानो देवशक्तिभिः अन्यन्ताम् असुरा शीघ्रं मम प्रीत्याः चण्डिकाम् ततो देवी शरीरात् विनिष्कान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतैनादिनी साक्षादुम्रजटिलम् ईशानमपराजिता दूतं गच्छ भगवन् पार्श्वं शुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावतिर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु अविभुजः बीजं प्रयात पातालं यदि जीवितुमिच्छत बलाबले पादत चेद् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत तृप्यन्तु मत्स्युवापि चितेन वः यतो नियुक्तो दैत्येन तया देव्या शिवस्वयं शिवदूतीति लोकेऽस्मिन् ततः साक्षात्मागता तेऽपि श्रुत्वा वसो देव्याः सर्पाख्यातं महासुराः अमर्षा पूरिता जग्मुः
यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे सरशक्ति इष्टिभिः पवशूद्रतामर्षात् तां देवीम् अमरारेव सा च तान् प्रगितान् बाणान् शूलशक्तिपरसद्भान् चिच्छेदलीलयाज्ञात धनुर्मुक्तैर्महेशभिः तस्यागतः सताकाली शूलपातविदारितान् तद्वाङ्गपोतितां चारीन् कुर्वती व्यसरत्तदा कमण्डलु जलाक्षेप अत वीर्यान् अतौजसः ब्रह्माणि चाकरोत् शत्रून् येन स्नद्धावती माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्याज्जगान कौमारी तथा सत्यातिकोपना ऐन्द्रीकुलिसपातेन सतसो दैत्यदानवाः कीर्तिविदारिता पृथ्व्याम् उजिरौगप्रवर्षिणः कुन्दप्रहारविध्वंसा वंशाग्रशतवक्षसः पारागमोक्षानपतन् चक्रेण च विदारिताः नखे विदारितां चान्यान् दक्षयन्ती महासुरान् नारसिंही तथा राजौ नादा पूर्णदिगम्बरा चण्डाट्टहासैरसुराः श्रीदूतविदूषिताः केतु पृथिव्यां पतितां सां सखा दातः सा तदा इति मातृगणं क्रुद्धं वर्धयन्तं महासुरान् विश्वाद्युपाये विविधैः येषु देवायुसैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मातृगणार्जितान् योद्धुमव्यायो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमो पतत्यस्य शरीरतः समुत्पत्ति मेदिन्यां तत्प्रमाणस्तदासुरः कीदेशगदापाणिर् इन्द्रशक्त्या महासुरः ततश्चैन्द्री स वज्रेण रक्तबीजमताडयत् कुलिशेन अतस्यासु बहुसुश्रावसोनितं समुत्तस्तु ततो योधाः तद्रूपास्तत्पराक्रमाः यावन्तः पतितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जाताः तद्वीर्यबलविक्रमाः तेषापि दुस्तत्र पुरुषा रक्तसम्भवाः समं मातृभिः अत्युग्रं तत्र पातातिभीषणं पुनश्च वज्रपातेन कथमस्य शिरो यदा भवादरक्तं पुरुषाः ततो जाता सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रीतमसुरेश्वरं वैष्णवी चक्रभिन्नस्य उग्रस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महाश्रैः सत्या जगानकौमारी वाराहीशततासिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं तथापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्यागतस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघ सेना सञ्चतसोऽसुराः तैषासुरासुरसम्भूतैः असुरैः सकलं जगत् व्याप्तमासीत् ततो देव धर्मा जग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा सन्धिका प्राकसत्वर वाचकालीं चामुण्डे विस्तीर्णं वदनं कुरु मत्स्यस्त्रसम्पातसम्भूतान् रक्तबिन्दुर्महासुरान् रक्तबिन्दो प्रतिष्ठत्वं भक्तेनानेन वेदिना भक्षयन्ती शररणे तदुत्पन्नान् महासुरान् एवमेषयं दैत्यः क्षीणरक्तो गमिष्यति पच्यमाना स्वयासोग्र न सोत्पश्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सावाजभानात् गदया तत्र चण्डिकां नच्चास्या वेदनां चक्रे तथा पापवोल्पिकाम् अपि तस्य देहातु बहुसुश्रावशोणितं ततस्तत्पत्रेण चामुण्डा सम्प्रतीक्षति मुखे समुद्गता यस्य रक्तपातान् महासुराः तां चामुण्डा पपोतस्य च शोणितं देवी शूलेन वज्रेण बाणैरसिभिरिष्टिभिः जगानरक्तबीजं तं चामुण्डापि च शोणितं
स कपातमहिष्टे शस्त्रसङ्गसमानतर वीरक्तस्य महीपाल तत्तबीजो महासुरः ततस्ते अर्षमतुलम् अवापुंसि दशा नृप तेषां मातृगणो जातो ननर्दाशृङ्मदोद्गतः। ओम जय जय श्री मार्कंडेय पुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये रक्तबीजवदो नाम अष्टमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।